श्रीहयग्रीवकवचम्। पार्वत्युवाच देवदेव महादेव करुणाकर शंकर त्वया प्रसादशीलेन कथितानि रमापतेः बहूनामवताराणां बहूनि कवचानि च इदानीं श्रोतुमिच्छामि हयास्य कवचं विभो। शिव उवाच देवि प्रियं वदे तुभ्यं रहस्यमपि मत्प्रिये अलशाम्बुधिपीयूषं हयास्य कवचं वदे। महाकल्पान्तयामिन्यां सञ्चरं स्तु हरिस्वयं लीलया हयवक्त्राख्यरूपमास्थाय यो हरत् पुत्रवात्सल्यतो मह्यं विरिञ्चिरुपदिष्टवान्। हयास्य कवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः चन्दोरुष्टुप् तथा देवो हयग्रीव उदाहृतः। ह्रौं बीजं तु समाख्यातं ह्रीं शक्तिः समुदाहृता। ॐ कीलकं समाख्यातमुच्चैरुत्कीलकं तथा लक्ष्मीकराम्बोरुहहेमकुम्भ पीयूषपूरैरभिषिक्तशीर्षं व्याख्याक्षमालाम्बुजपुस्तकानि हस्तैर्वहन्तं हयतुण्डमीडे। सुधासिक्तशिरः पातु फालं पातु शशिप्रभः दृशौ रक्षतु दैत्यारिः नासां वाग्जृम्भवारिभिः। श्रोत्रं पातु स्थिरश्रोत्रः कपालौ करुणानिधिः। मुखं पातु गिरां स्वामी जिह्वां पातु सुरारिहृत् हनूं हनुमतः सेव्यः कण्ठं वैकुण्ठनायकः। ग्रीवां पातु हयग्रीवः हृदयं कमलाकरः। उदरं विश्वभृत्पातु नाभिं पङ्कजलोचनः। मेढ्रं प्रजापतिः पातु ऊरू पातु गदाधरः। दानुनी विश्वभृत्पातु जङ्घे च जगतां पतिः। गुल्फो पातु हयध्वंसी पादौ विज्ञानवारिधिः। प्राच्यां रक्षतु वागीशः दक्षिणस्यां वरायुधः। प्रतीच्यां विश्वभृत्पातु उदीच्यां शिववन्दितः। ऊर्ध्वं पातु हरिः साक्षात् अधः पातु गुणाकरः। अन्तरिक्षे हरिः पातु विश्वतः पातु विश्वसृट्। यजेतत्कवचं धीमान् सन्नह्येन्निजविग्रहे। दुर्वादिराक्षसव्यूहैः सकताचिन्न बाध्यते। पठेत्यजेतत्कवचं त्रिसन्ध्यं भक्तिभावितः। मूढोऽपि गीष्पतिस्पर्धी जायते नात्र संशयः।